यस्याः कदापि वसनाञ्चलखेलनोत्थ धन्यातिधन्यपवनेन कृतार्थमानि। योगीन्द्रदुर्गं गतिर्मधुसूदनोऽपि तस्या नमोऽस्तु वृषभानुभुवो दिशेऽपि। ब्रह्मेश्वरादिसुदुरूहपदारविन्द श्रीमत्परागपरमाद्भुतवैभवाया सर्वार्थसाररसवर्षिकृपार्धदृष्टे सतस्या नमोऽस्तु वृषभानुभुवो महिम्ने। यो ब्रह्मरुद्रशुकनारदभीष्ममुखे रालक्षितो न सहसा पुरुषस्य तस्य सद्यो वशीकरणचूर्णमनन्तशक्तिं तं राधिकाचरणरेणुमनोस्मरामि। आधाय मूर्धनि यदा पुरुदारगोप्य काम्यं पदं प्रियगुणैरपि पीच्छमौले भावोत्स्वेन भजतां रसकामधेनुं तं राधिकाचरणरेणुमहं स्मरामि। दिव्यप्रमोदरससारनिजाङ्गसङ्ग पीयूषवीचिनिचयैरभिषेचयन्ति कन्दर्पकोटिशरमूर्छितनन्दसूनु सञ्जीवनी जयति कापि निकुञ्जदेवी तन्नः प्रतिक्षणचमत्कृतचारुलीला लावण्यमोहन्महामधुराङ्गभङ्गी राधाननं हि मधुराङ्गकलानिधान माविर्भविष्यति कदा रससिन्धुसारम्। यत् किङ्करीषु बहुशः खलु काकुवाणी नित्यं परस्य पुरुषस्य शिखण्डमौले तस्या कदा रसनिधेर्विषभानुजाया सततकेलिकुञ्जभवनाङ्गणमार्जनी स्याम्। वृन्दानि सर्वमहतामपहाय दूराद् वृन्दाटवीमनुसरप्रण्येन चेतः सत्तारणीकृतस्वभावसुधारसौघं राधाभिधानमिह दिव्यनिधानमस्ति। केनापि नागरवरेण पदे निपत्य सम्प्रार्थितैकपरिरम्भरसोत्सवाय सभ्रूविभङ्गमतिरङ्गनिधे कदा ते श्रीराधिके नहि नहिन्ति गिरशृणोमि। यत् पादपद्मनखचन्द्रमणिछटाया विस्फूर्जितं किमपि गोपवधूष्वदीर्षि पूर्णानुरागरससागरसारमूर्ति सा राधिका मयि कदापि कृपां करोतु। उज्जृम्भमाणरसवारिनिधेरस्तरङ्गै रङ्गैरिव प्रणयलोलविलोचनाया तस्या कदानुभविता मयि पुण्यदृष्टि वृन्दाटवी नवनिकुञ्जगृहाधिदेव्या वृन्दावनेश्वरी तवेव पदारविन्दं प्रेमामृतेकमकरन्दरसौघपूर्णं हृद्यर्पितं मधुपते स्मरत तापमुग्रं निर्वापयत्परं शीतलमाश्रयामि। राधाकरावचितपल्लववल्लरीके राधापदाङ्कविलसन्मधुरस्थलीके राधायशोमुखरमत्तखगावलीके राधाविहारविपिने रमतां मनो मे। कृष्णामृतं चलविगाढुमितीरिताहं तावत्सहस्वरजनी सखी यावदेति। इत्थं विहस्य वृषभानुसुतेह लप्से मानं कदा रसदकेलिकदम्बजातम्। पादाङ्गुलीनिहितदृष्टिं पत्रपिष्णुं दुरादुदीक्ष्य रसिकेन्द्रमुखेन्दुबिम्बं वीक्षे चलत्पदगतिं चरिताभिरामां झङ्कारनूपुरवतीं वत कर्हि राधाम्। उज्जागरं रसिकनागरसङ्गरङ्गै कुञ्जोदरे कृतवती नु मुदा रजन्यां सुस्नापिता हि मधुनैव सुभोजिता त्वं राधे कदा स्वपिशिमत्करलालिताङ्घ्रिं। वैदगध्यसिन्धुर्नुरागरसैकसिन्धुर् वात्सल्यसिन्धुरतिसान्द्रकृपैकसिन्धु लावण्यसिन्धुर्मृच्छविरूपसिन्धु श्रीराधिका स्फुरतु मे हृदि केलिसिन्धु। दृष्टवैव चम्पकलतेव चमत्कृताङ्गी वेणुध्वनिं क्वच निशम्य च विह्वलाङ्गी सा श्यामसुन्दरगुणैरनुगीयमाने प्रीता परिष्वजतु मां वृषभानुपुत्रीं। श्रीराधिके सुरतरङ्गिनितम्बभागे काञ्चीकलापकलहंसकलानुलापे मञ्जीरशिञ्जितमधुव्रतगुञ्जिताङ्घ्रि पङ्केरुहे शिशिरयस्वरसच्चटाभिः। श्रीराधिके सुरतरङ्गिणी दिव्यकेली कल्लोलमालिनि लसद्वदनारविन्दे श्यामामृताम्बुनिधि सङ्गमतीव्रवेगी न्यावर्तनाभिरुचिरे मम सन्निधेहि। सत्प्रेमसिन्धुमकरन्दरसौघधारा सारानज सम्भ्रमितसप्रवदाश्रितेषु श्रीराधिके तव कदा चरणारविन्दं गोविन्दजीवनधनं शिरसा वहामि। सङ्केतकुञ्जमनुकुञ्जरमन्दगामि न्यादाय दिव्यमृदुचन्दनगन्धमाल्यं त्वां कामकेलिरभसेन कदा चलन्तीं राधे अनुयामि पदवीमुपदर्शयन्ति। गत्वा कलिन्दतनया विजनावतार मुदवर्तयन्त्यमृतमङ्गमनङ्गजीवं श्रीराधिके तव कदा नवनागरेन्द्रं पश्यामि मग्ननयनं स्थितमुच्चनीपे। सत्प्रेमराशिसरसो विकसत्सरोजं स्वानन्दसीधुरससिन्धुविवर्धनेन्दुं तच्छ्रीमुखं कुटिलं कुन्तलं भृङ्गजुष्टं श्रीराधिके तव कदा विलोकयिष्ये। लावण्यसाररससारसुखैकसारे कारुण्यसारमधुरच्छविरूपसारे वैदग्ध्यसाररतिकेलिविलाससारे राधाभिधे मम मनोखिलसारसारे। चिन्तामणिः प्रणमतां व्रजनागरीणां चूडामणि कुलमणिर्वृषभानुनाम्ना सा श्यामकामवरशान्तिमणिर्निकुञ्ज भूषामणिर्हृदयसम्पुटसन्मणिर्न मञ्जूस्वभावमधिकल्पलतानिकुञ्जं व्यञ्जन्तमद्भुतकृपारसपुञ्जमेव प्रेमामृताम्बुधिमगाधं बाधमेतं राधाभिधं द्रुतमुपाश्रय साधुचेत श्रीराधिकां निजविटेन सहालपन्तिं शोणाधरप्रसृमरच्छविमञ्जरीकां सिन्दूरसंवलितमौक्तिकपङ्क्तिशोभां या भावये दशनकुन्दवतीं सधन्य पीतारुणच्छविमन्नन्ततडिलताभां प्रौढानुरागमदविह्वलचारुमूर्तिं प्रेमास्पदां व्रजमहीपति तन्महीशो गोविन्दवन्मनसि तां निदधामि राधां। निरमाय चारुमुकटं नवचन्द्रकेण गुञ्जाभिरारचितहारमुपाहारन्ति वृन्दाटवी नवनिकुञ्जगृहाधिदेव्या श्रीराधिके तव कदा भवितास्मि दासी। सङ्केतकुञ्जमनुपल्लवमास्तरितुं तत्प्रसादमभितः खलु संवरितुं त्वां श्यामचन्द्रमभिसारयितुं धृताशे श्रीराधिके मयि विधेहि कृपाकटाक्षं। दूरादपास्य स्वजनान् सुखमर्थकोटिं सर्वेषु साधन्वरेषु चिरं निराश वर्षन्तमेव सहजाद्भुतसौख्यधारां श्रीराधिकाचरणरेणुमहं स्मरामि। वृन्दाटवी प्रकटमन्मथ कोटिमूर्ते कस्यापि गोकुलकिशोरनिशाकरस्य सर्वस्वसम्पुटमिव स्तंशात् कुम्भद्वयं स्मर मनो वृषभानुपुत्र्या। सान्द्रानुरागरससारसरः सरोजं किंवा द्विधा मुकुलितं मुखचन्द्रभासा तन्नूतनस्तन्युगं वृषभानुजाया स्वानन्दसीधुमकरन्दघनं स्मरामि। क्रीडासरः कनकपङ्कजकुण्मलाय स्वानन्दपूर्णरसकल्पतरोफलाय तस्मै नमो भुवनमोहनमोहनाय श्रीराधिके तव नवस्तन्मण्डलाय। पत्रावलिं रचयितुं कुचयो कपोले बद्धुं विचित्रकबरीं नवमल्लिकाभिः अङ्गं च भूषयितुमाभरणैर्धृताशे श्रीराधिके मयि विधेहि कृपावलोकम्। श्यामेति सुन्दर वरेति मनोहरेति कन्दर्पकोटिललितेति सुनागरेति सोतकण्ठमहनि गृणति मुहुराकुलाक्षी सा राधिका मयि कदानुभवेत् प्रसन्ना। वेणुकरानिपतितः स्खलितं शिखण्डं भ्रष्टं च पीतवसनं व्रजराजसूनो यस्या कटाक्षशरपातविमूर्छितस्य तां राधिकां परिचरामि कदा रसेन। तस्या अपाररससारविलासमूर्तेर् आनन्दकन्दपरमाद्भुतसौम्यलक्ष्मया ब्रह्मादिदुर्गं गतेर्वृषभानुजाया कैङ्कर्यमेव मम जन्मनि जन्मनि स्यात्। पूर्णानुरागरसमूर्तितडिलताभां ज्योतिपरं भगवतोरतिमद्रहस्यं यत् प्रादुरस्ति कृपया वृषभानुगेहे स्यात् किङ्करी भवितुमेव ममाभिलाषा। प्रेमोलसद्रसविलासविकासकन्दं गोविन्दलोचनवितृप्तचकोरपेयं सिञ्चन्तमद्भुतरसामृतचन्द्रिकौघे श्रीराधिकावदनचन्द्रमहं स्मरामि। सङ्केतकुञ्जनिलये मृदुपल्लवेन क्लृप्ते कदापि नवसङ्गभयत्रपाढ्याम् अत्याग्रहेण करवारिरोहे गृहीत्वा नेष्ये विटेन्द्रशयने वृषभानुपुत्रीं सद्गन्धमाल्यनवचन्द्रलवङ्गसङ्ग ताम्बूलसम्पुटमधीश्वरी मां वहन्ति। श्यामं तमुन्मदरसादभिसंसरन्ति श्रीराधिके करुणयानुचरिं विधेहि। श्रीराधिके तव नवोद्गं चारुवृतं वृक्षोजमेव मुकुलद्वयलोभनीयं श्रोणिं दधद्रसगुणैरूपचीयमानं कैशोरकं जयति मोहनचित्तचोरं संलापमुच्छलदनङ्गतरङ्गमाला संशोभितेन वपुषा व्रजनागरेण प्रत्यक्षरं शरदपाररसामृताब्धिं श्रीराधिके तव कदानुशृणोम्यदूरात्। अङ्कस्थितेऽपि दयिते किमपि प्रलापं हा मोहनेति मधुरं विधत्य कस्मात् श्यामानुरागमदविह्वलमोहनाङ्गी श्यामामणिरय जयति कापि निकुञ्जसीम्नि। कुञ्जान्तरे किमपि जातरसोत्सवाय श्रुत्वा तदालपितशिञ्जितमिश्रितानि श्रीराधिके तव रः परिचारिकाहं द्वारस्थिता रसहृदे पतिता कदा स्याम्। वीणां करे मधुमतिं मधुरस्वराता माधाय नागरमणिमयं शिरोमणिभावलीलां गायन्त्यहो दिनं पारमिवाश्रुवर्षैर्दुःखानयत्यन्तः सा हृदि मे अस्तु राधा। अन्योन्यहासपरिहासविलासकेलि वैचित्र्यजृम्भितमहारसवैभवेन वृन्दावने विलसिता परितं विदग्ध द्वन्द्वेन केनचिदहो हृदयं मदीयं महाप्रेमोन्मीलन् वरससुधा सिन्धुलहरी परिवाहिर्विश्वं स्नपैर्दिवनेत्रान्तनटनैः तडिनमाला गौरं किमपि नवकैशोरमधुरं पुरन्ध्रीणां चूडाभरणनवरत्नं विजयते। अमन्दप्रेमाङ्कश्लथसकलनिर्बन्धहृदयं दयापारं दिव्यच्छपि मधुरलावण्यललितम् अलक्ष्यं राधाख्यं निखिलनिगमैरप्यतितरां रसाम्भोधिसारं किमपि सुकुमारं विजयते। दुकूलं बिभ्राणामथ कुचतटे कञ्चुकपटं प्रसादं स्वामिन्यासवकरतलदत्तं प्रणयत स्थितां नित्यं पार्श्वे विविधपरिचर्यैकचतुरां किशोरीमात्मानं किमिह सुकुमारीं नौकल्ये विचिन्वन्ति केशान् क्वचन करजैकञ्चुकपटं क्वचाप्यामुचन्ति कुचकनकदिव्यतकलशयो सुगुल्फेनयस्यन्ति कवचन्मणिमञ्जीरयुग्लं कदास्यां श्रीराधे तव सुपरिचारिण्यहमहो। अतिस्नेहादुच्चैरपि च हरिनामानि गृह्णत् तथा सौगन्धार्धिर्बहुभिरुपचारेश च यजत् परानन्दं वृन्दावनमनुचरन्तं च दधतो मनो मे राधायपत् मृदुलपद्मे निवस्तु।